मान्याः सुधीयः सर्वेभ्यो नमो नमः। अद्य एतद्धातोः लिटि लकारे अवशिष्टानि रूपाणि साधयितुं प्रयत्यते। एका च उपदेशेनुदात्तात् इति सूत्रार्थो विवृतः। तत् सूत्रस्थाः पंक्तयः अपि व्याख्याताः। मन्ये भवद्भिः सम्यक्तया ते अर्थाः अवगताः स्युः। यदि कस्यचन श्रोतुः कस्मिंश्चिदपि विषये काचन आशंका स्यात्, कश्चन संदेहः स्यात्, काचित् अस्पष्टता अनुभूयेत, केचन प्रश्नाः स्युः, तर्हि भवद्भिः श्रोतृभिः सर्वैरेव निःसंशयं स्वकीयाः प्रश्नाः तैस्तैर्माध्यमैः उपस्थापनीयाः। तेषां यथाशक्यं समाधानं विधातुं प्रयतिष्यते अस्माभिः। एधाञ्चक्रिषे इति मध्यम पुरुषैक वचने यद रूपम तत् साधितम्। इदानीं मध्यम पुरुष द्विवचने एधाञ्चक्राथे इति रूपम साधितानि रूपाणि तेषां रूपाणां साधनाय या प्रक्रिया तां प्रक्रियां स्मारयितुं पुनः एकवारम् उच्यते। वृद्ध्यर्थकात् एतद्धातोः परोक्षे लिट् इति परोक्षानद्यतन भूतकालिक क्रियायां लिटि लकारे लिटः स्थाने मध्यम पुरुष द्विवचने आतामि आदेशे प्राप्ते तं बाधित्वा एतद्धातोः इजादेः गुरुमतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण लिटि परे आम् प्रत्ययो भवति। आमः परस्य लिटः आमः इति सूत्रेण लोपो भवति। एधाम् इत्यस्य कृदन्तत्वात् प्रातिपदिक संज्ञायां स्वाद्युत्पत्तिर्भवति। तस्य मतभेदेन अव्ययात् अप्सुपः इति वा आमः इति वा लोपो भवति। तदनन्तरं एताम् एधाम् इति आमन्तात् शब्दात् क्रेलिट् भूलिट् अस्लिट् इति एतेषां त्रयाणाम् अनुप्रयोगो भवति। क्रेञ्च अनुप्रयुज्यते लिटि इति सूत्रेण। तत्र प्रथमं क्रेलिट् इति अनुप्रयोगे सति रूपाणि उच्यन्ते। पश्चात्तु भूलिट् अस्लिट् इत्यनयोः अपि अनुप्रयोगयोः यानि रूपाणि जायन्ते तानि वक्ष्यन्ते। इदानीं क्रीलिट् इति अनुप्रयोगे रूपम् उच्यते। क्रीलिट् इत्यत्र लिटः स्थाने मध्यम पुरुष द्विवचने आथाम् आदेशे एधां क्री आथाम् इति रूपं जातम्। आथामः टेः आम् इत्यस्य स्थाने टित आत्मने पदानां टेरे इति एत्वे कृते एधां क्री आथे इति रूपं जातम्। प्रत्यये परे धातोः रडिकारस्य यणं बाधित्वा गुणः प्राप्तो भवति सार्वधातुकार्धधातुकयोः इति सूत्रेण। तस्य गुणस्य निषेधार्थं प्रत्ययस्य कित् संज्ञा विधातव्या असंयोगाल् लिट् कित् इति सूत्रेण। प्रत्ययस्य कित्वे सति किङिति च इति गुणनिषेधो भवति। गुणनिषेधे कृते पुनः
यण प्राप्तो भवति तम यणं बाधित्वा प्रथमं दुर्वचनार्थं सूत्रं प्रयुज्यते दुर्वचने चेति अनेन सूत्रेण द्वित्वे कार्ये विधातव्ये सति पूर्वं यणादेशो न भवति अच आदेशो न भवति अर्थात पूर्वं द्वित्वं भवति लिटि धातोरनभ्यासस्य इति सूत्रेण क्री शब्दस्य द्वित्वे कृते क्री क्री आथे इति रूपे जाते पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे ऋकारस्य उरत् इति सूत्रेण अत्वे उरण रपर इति रपरत्वे कर क्री आथे इति जाते अभ्यासे हलादि शेषः इत्यनेन रेफस्य लोपे ककारस्य कुहोश्चुः इति चुत्वे चकारे च क्री आथे इति रूपे संजाते सति अनन्तरं भवति यणादेशः यणि कृते चक्राथे इति रूपम् एधाम शब्देन योगे एधाम शब्दस्य मकारस्य अनुस्वारे परशवर्णे एधाई चक्राथे इति रूपं सिद्धम् एवमेव मध्यम पुरुष बहुवचने सर्वा प्रक्रिया इदानीं नोच्यते एक बारं स्मारितम् इदानीम् एधां क्री लिट् इत्यत्र लिटः स्थाने मध्यम पुरुष बहुवचने ध्वमि आदेशे एधां क्री ध्वम् अत्र ध्वमः टेः अम् इत्यस्य टित आत्मने पदानां टेरे इति एत्वे एधां क्री द्वे इत्यत्र द्वे इति प्रत्ययः वलादिः आर्धातुक संज्ञकः अस्ति लिट् इति सूत्रेण लिडादेशस्य आर्धातुक संज्ञा विहिता तस्य इडागमः प्राप्तो भवति आर्धातुकस्य वलादेः इत्यनेन तस्य इडागमस्य निषेधः क्रियते एका च उपदेशे नुदात्तात् इति सूत्रेण उपदेशे यो धातुः एकाच त्रिधातुः एकाच वर्तते अनुदात्तश्च उपदेशे अनुदात्तः वर्तते अतः तस्मात् परस्य द्वे इत्यस्य बलादेः आर्धातुकस्य इडागम निषेधः कृतः तदनन्तरं क्री शब्दस्य पूर्ववत् द्वित्वे अभ्यास कार्ये कृते च क्री द्वे इति रूपं जातम् अत्र द्वे शब्दस्य धकारस्य स्थाने ढत्वं विधातुं सूत्रम् अस्ति तद् उच्यते सूत्रमस्ति इनः शीध्वं लुङ्लिटां धोङ्गात् सूत्रेऽस्मिन् इणः इति पंचम्येकवचनान्तं पदम् शीध्वं लुङ्लिटाम् इति षष्ठी बहुवचनान्तं धः इति ध इत्यस्य व्यञ्जनमात्रस्य षष्ठ्येकवचने रूपम् अंगात् इति पंचम्येकवचनान्तम् अपदान्तस्य मूर्धन्यः इति अधिकारसूत्रं वर्तते तस्मात् मूर्धन्यः इति अनुवर्तते अंगात् इति विशेष्यम् इणः इति तस्य विशेषणम् तत्र तदन्त विधिर्भवति विशेषणं तदन्तस्य संज्ञा भवति येन विधिस्तदन्तस्य इत्यनेन अतः इणः इत्यस्य अर्थो भवति इण्णन्तात् अंगात् पंचमी वर्तते अतः तस्मात् द्वितीयोत्तरस्य इति परिभाषया तस्मात् अव्यवहितस्य परस्य कार्यं भविष्यति के अव्यवहित पराः ते सन्ति शीध्वं लुङ् लिटः शीध्वं च लुङ् च लिट् च इति शीध्वं लुङ् लिटः इतरेतरयोगद्वन्द्वः तेषां शीध्वं लुङ् लिटाम् इण्णन्तात् अंगात् परः
यह षेध्वम् इण्णन्तात् अंगात् परः यः लुङ् तस्य यः धकारः इण्णन्तात् अंगात् परः यः लिट् तस्य यः धकारः तस्य धकारस्य मूर्धन्यादेशो भवति धकारस्य मूर्धन्यो भवति ढकारः बाह्य प्रयत्न साम्यात् संभारनाद घोष महाप्राणस्य धस्य तादृशः एव वर्ग चतुर्थः ढकारः। सूत्रस्य अर्थः अवगतः। इण्णन्तात् अंगात् परेषां षेध्वं लुङ् धस्य मूर्धन्यः स्यात् इति सूत्रार्थः अस्ति। अत्र प्रयोगे सूत्रार्थं घटयन्तु प्रयोगः वर्तते एधां च क्री द्वे अत्र इण्णन्तम् अंगं वर्तते च क्री इति यस्मात् क्री धातोः यः ध्वं प्रत्ययो विहितः तस्मिन् ध्वम् इति प्रत्यये परेषति द्वे इति प्रत्यये परेषति तदादेः शः क्री धातुः आदिः यस्य स समुदायः कः द्वित्वे कृते चक्री इति स च इण्णन्तः वर्तते ऋडिकारः इण् अस्ति ऋडिकारान्तत्वात् चक्री इति अंगम् इण्णन्तम् अस्ति तस्मात् इण्णन्तात् अंगात् परः यः लिट् लकारः तदादेशः यः द्वे इति प्रत्ययः तस्य यः धकारः तस्य धकारस्य स्थाने मूर्धन्यः ढकारः आदेशो भवति। अनेन सूत्रेण धकारस्य मूर्धन्ये ढकारे कृते किं रूपं जातं च क्रीड्वे एधाम इति शब्देन योगे मकारस्य अनुस्वारे परसवर्णे एधां च क्रीड्वे इति रूपं सिद्धम्। एवमेव मध्यम पुरुषस्य त्रिषु अपि वचनेषु अन्या प्रक्रिया पूर्ववदेव मध्यम पुरुषैक वचने लिटः स्थाने इडादेशे एधां क्री ए इत्यत्र यणं बाधित्वा दुर्वचने च इति धातोर द्वित्वे अभ्यासे उरदत्वे हलादिशेषे ककारस्य चुत्वे च क्री ई इत्यस्य एत्वे टित आत्मने पदानां टेरे चक्री ए ऋडिकारस्य यणि चक्रे तेन सह एधाम इति शब्दस्य योगे एधां चक्रे इति रूपम्। तथैव द्विवचने लिटः स्थाने बहि इति आदेशे बहुवचने लिटः स्थाने महि इति आदेशे क्री वहि क्री महि इत्यत्र इडागमः प्राप्तः। वहेः महेश्च बलादित्वात् आर्धातुकत्वाच्च तस्य इटः निषेधः क्रियते एका च उपदेशेन उदात्तात् इति सूत्रेण। इडागम निषेधे धातुर्द्वित्वे अभ्यास कार्ये चक्रीवहि चक्रीमहि इकारस्य टेः एत्वं भवति टिता आत्मने पदानां टेरे इति सूत्रेण तर्हि रूपं जायते चक्रीवहे चक्रीमहे एधां शब्देन योगे मकारस्य अनुस्वार परसवर्णयोः कृतयोः एधां चक्रीवहे एधां चक्रीमहे रूपे सिद्धे। एवंच एतद्धातोः लिटि लकारे क्रीलिट् इत्यनुप्रयोगे कृते सति सर्वाणि रूपाणि सिद्धानि। ज्ञातानि? काचित् शंका वर्तते, कश्चन प्रश्नः अस्ति? तर्हि अग्रे लिटि लकारे एव द्वितीयः अनुप्रयोगः वक्तव्यः। आमन्तात् यथा क्रीलिट् इति अनुप्रयोगो भवति तथैव भूलिट् इत्यनुप्रयोगोऽपि भवति। यतोहि
तत्र सूत्रे क्रिय इति प्रत्याहार ग्रहणम अस्ति। तेन क्रि भू अस् एतेषां त्रयाणां धातूनां ग्रहणं भवति। प्रत्याहारान्तर्गतोऽपि संपदिः अत्र न गृह्यते यतोहि सः विशेषक्रियावाची वर्तते। तस्य आम प्रत्यय प्रकृतिभूत धातोः अर्थेन विशेषक्रियया सह अभेदान्वयो भवितुं नार्हति। अतः इदानीं भू लिट् इत्यस्य अनुप्रयोगः क्रियताम्। भू धातोः लिटि लकारे रूपाणि अस्माभिः सर्वाणि पूर्वम् एव साधितानि। रूपाणि यथावत् साधितानि अस्ति, तां साधन प्रक्रियां स्मरन्तु। भूधातोः लिटि लिटः स्थाने प्रथम पुरुषैकवचने तिपि। अत्र तु आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रं न प्रवर्तते, यतोहि आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे क्रियः इत्यनेन शब्देन केवलं क्रिय धातुः एव गृह्यते। अत्र प्रत्याहार ग्रहणं नास्ति। प्रत्याहार ग्रहणं केवलं क्रिय चानुप्रयुज्यते लिटि इति सूत्रे एव वर्तते। तत्रैव क्रिय शब्देन त्रयाणां धातूनां ग्रहणम् अस्ति। आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे क्रिय शब्दः क्रिय धातोः एव बोधकः। तथैव आचार्यैः भाष्यकारादिभिः व्याख्यातत्वात्। अतः भूधातोः आत्मनेपदं न भवति। यदा भावे कर्मणि च लकारः आयास्यति तदा तु भावकर्मणोः इति सूत्रेण आत्मनेपदं भविष्यति। इदानीं तु कर्तरि लकाराणां रूपसिद्धिः क्रियते। लकाराः कर्तरि अपि भवन्ति, कर्मणि अपि भवन्ति, भावे अपि भवन्ति। इदानीं या प्रक्रिया प्रचाल्यते सा कर्तरि लकाराणां। भूधातोः कर्तरि लकारे परस्मैपदे लिटः स्थाने प्रथम पुरुषैकवचने तिवादेशे भू अ इत्यत्र भूशब्दस्य भुगागमो भवति। भुगो भुग् लुङ् लिटोः। लिट् लकारः अस्ति, तदादेशः नल् प्रत्ययः अनुबन्धलोपे कृते अ इति अजादिः अस्ति व्यपदेशिवद् भावेन। तस्मिन् परे भूधातोः भुगागमः भवति। गुणम् अपि बाधित्वा वृद्धिम् अपि बाधित्वा। णलि परे प्रथमं सार्वधातुकार्धातुकयोः इत्यनेन गुणः प्राप्तः। तं गुणं बाधित्वा नलः णित्वात् अचो णिति इति वृद्धिः प्राप्ता। ताम् अपि बाधित्वा भुगागमः भवति। नित्यत्वात् वक् गुणवृद्धि बाधते इति तत्र आचार्याणां पंक्तिरस्ति। बुकि कृते भूव इति रूपं जायते। भूव अ तस्य भुगागम सहितस्य भूव इत्यस्य दिक्ष प्रचलन न्यायेन समुदायस्य द्वित्वं भवति। लिटि धातोरनभ्यासस्य इति भूव भूव अ पूर्वस्य अभ्याससंज्ञायां तत्र हलादिशेषे वकारस्य लोपे भू भूव अ ह्रस्वः इति उकारस्य ह्रस्वे भू भूव अ उकारस्य भवतेरः इति अकारादेशे भ भूव अ भकारस्य अभ्यासे चर्च इत्यनेन जस्त्वे। भकारस्य जस्त्वं बकारः बभूव अ वर्ण सम्मेलने बभूव इति रूपम् एधाम शब्देन योगे एधाम बभूव। मकारस्य अनुस्वारो भविष्यति। अनुस्वारस्य परसवर्णः पुनः मकारः भविष्यति। परः भकारः अस्ति, तस्य परसवर्णः पवर्ग पंचमः मकारो भविष्यति। परसवर्णाभावे वापदान्तस्य इत्यनेन विकल्पेन भविष्यति। परसवर्णाभाव पक्षे अनुस्वारः एव स्थास्यति। एधाम बभूव। एवं अग्रे अपि सर्वाणि रूपाणि योजनीयानि एधाम इत्यनेन सह। तर्हि भूलित् इत्यनुप्रयोगे सति रूपं भवति
एधाम बभूव एधाम बभूवतु एधाम बभूवुः एधाम बभूविथ एधाम बभूवतु एधाम बभूव एधाम बभूव एधाम बभूविव एधाम बभूविम। एतानि रूपाणि भू लिट् इति अनुप्रयोग पक्षे साधितानि। एवं तृतीयः अनुप्रयोगः भवति अस् लिट् इत्यस्य। लिट् पर्कस्य अस् धातोः। तत्र अस् धातोः अनुप्रयोगे कृते सति कानि रूपाणि सिद्ध्यन्ति इति वक्तव्यम्। एधाम् अग्रे अस् लिट्। निरादेशाः परस्मैपदसंज्ञकाः तिवादयः आदेशाः भविष्यन्ति। तेषां तिवादीनां स्थाने नलादयः आदेशाः भविष्यन्ति। परस्मैपदानां णलतुषु स्थलतुष णल्वमः इति सूत्रेण तिपः स्थाने णल्, तसः स्थाने अतुष्, झेः स्थाने उस्, सिपः स्थाने थल्, थसः स्थाने अथुस्, थस्य स्थाने अ, मिपः स्थाने णल्, वसः स्थाने वस्, मसः स्थाने मस्। यथा भू धातु भवति तथैव अस् धातु अपि भवति। इदानीम् अस् धातोः स्थाने भूः आदेशो विहितो वर्तते अस्तेर्भूः इति सूत्रेण आर्थ धातु के। लिडादेशाः ये तिवादयः ते सन्ति आर्ध धातुक संज्ञकाः। लिट् च इति सूत्रेण लिडादेशस्तिङ् आर्ध धातुक संज्ञः स्यात्। लिडादेशाः ये तिवादयः तेषाम् आदेशाः ये नलादयः ते आर्ध धातुकाः सन्ति। अतः तेषु परेषु अस् धातोः स्थाने अस्तेर्भूः इति सूत्रेण भू इति आदेशः स्यात् इति आशंका अस्माकं मनसि उत्थातुं शक्यते। तस्य समाधानं स्वयं ग्रंथकारो ब्रवीति। किं कथयति? अनुप्रयोग सामर्थ्यात् अस्तेर् भूभावो न अन्यथा हि क्रश्चानुप्रयुज्यते इति क्रीभू इति वा ब्रूयात्। अस्तेर्भूः इति सूत्रम् अत्र न प्रवर्तते। अनुप्रयोग विषये अस् धातोः स्थाने आर्ध धातु के प्रत्यय परे सत्यपि अस्तेर्भूः इति सूत्रेण भूः आदेशो न भवति। कस्मान्न भवति? भू लिट् अस् लिट् अनयोः पृथक पृथक अनुप्रयोग सामर्थ्यात्। यदि अस् धातोः स्थाने अस्तेर्भूः इति सूत्रं प्रवर्तेत तर्हि भूधातोः यद् रूपं तदेव अस् धातोरपि रूपं। तर्हि एधान् चक्रे इति क्रीलिट् इत्यनुप्रयोगे एधां बभूव एधां बभूव इति भूलिटः अनुप्रयोगे अपि क्रीलिटः अनुप्रयोगे अपि रूपं स्यात्। तदा भूधातोः पृथक् अनुप्रयोगः अस् धातोश्च पृथक् अनुप्रयोगः व्यर्थः संजायेत। केवलं भूधातोः एव अनुप्रयोगः क्रियेत अथवा केवलं अस् धातोरेव अनुप्रयोगः क्रियेत। द्विविधे एव रूपे इष्टे यदि एधान् चक्रे इति एकम् एधां बभूव इति द्वितीयं तदा तु द्वयोः एव धातुओः अनुप्रयोगः कर्तव्यः स्यात्। त्रयाणां धातूनाम् अनुप्रयोगस्य आवश्यकता नास्ति। तदा प्रत्याहार ग्रहणं कृत्वा क्रिय चानुप्रयुज्यते लिटि इति सूत्रे क्रिय ग्रहणं व्यर्थम आपद्येत। क्रिय इति प्रत्याहार ग्रहणं अकृत्वा आचार्यः क्री भू इति ग्रहणं कुर्यात्।
क्री भू, क्री शब्दस्य भू शब्दस्य च समासे समाहार द्वंद्वे समासे कृते सति क्रीभू इति रूपम जायते। तो क्रीभू चानुप्रयुज्यते लिटि एवं सूत्रम कुर्यात्, अथवा क्री अस अनयोः धातयोः अनुप्रयोगे क्री अस क्रश क्रश्चानुप्रयुज्यते लिटि इति सूत्रम कुर्यात्। प्रत्याहार ग्रहणम किमर्थम कृतम सूत्रकारेण, प्रत्याहार ग्रहणम तु कृतम त्रयाणाम धातूनां लाभार्थम। तत्र यदि भूधातोः अनुप्रयोगे अपि तदेव रूपम, अस धातोः अनुप्रयोगे अपि तदेव रूपम स्यात्, तदा द्वयोः धातुओः पृथक पृथक अनुकरण विधानम व्यर्थम स्यात्। अतः भू अस अनयोः पृथक पृथक अनुप्रयोग विधान सामर्थ्यात् अत्र अस धातोः स्थाने भू आदेशो न भवति इति ज्ञाप्यते। तेन भू धातोः अनुप्रयोगे एधाम बभूव इति रूपम, अश धातोः अनुप्रयोगे च एधामास इति रूपम सिद्ध्यति। कथम एतत् सिद्ध्यति एधामास इति? एधाम इति तु शुभन्तं पदं साधितं, यथा अन्येषु प्रयोगेषु तथा अत्रापि। अनुप्रयोगः अश्लिट इत्यस्य वर्तते। अश्लिट इति अनुप्रयोगे कृते अस धातुः अपि परस्मैपदी वर्तते, तस्मात् परस्य लिटः स्थाने तिवादयः परस्मैपद संज्ञकाः आदेशाः भवन्ति, तेषां स्थाने नलादयः लिटि आदेशाः भवन्ति। प्रथम पुरुषैक वचने तिपः स्थाने नलि आदेशे कृते रूपम जातम अस अस धातोः द्वित्वं क्रियताम् लिटि धातोरनभ्यासस्य इति अस अस पूर्वस्य अभ्यासज्ञायां तत्र हलादिः शेषः इति सूत्रेण हलादिशेषः क्रियतां सकारलोपः विधीयताम्। सकारलोपे कृते रूपं जातम् अस अत्र अभ्यासे यः अकारः उत्तरखण्डे च यः अकारः तयोः अकारयोः स्थाने सवर्ण दीर्घं बाधित्वा अतो गुणे इति पररूपं प्राप्तम् अस्ति। तम पररूपं बाधित्वा अभ्यासे अकारस्य दीर्घ विधानार्थं सूत्रं वर्तते अत आदेः। द्विपदम इदं सूत्रम् अतः अत इत्यस्य षष्ठ्येकवचने रूपम् आदेः आदि शब्दस्य षष्ठ्येकवचने रूपं वर्तते। अत्र अनुवृत्तयः सन्ति। केषाम् अनुवृत्तयः सन्ति? अभ्यासस्य, अत्र लोपोऽभ्यासस्य इति सूत्रात् अभ्यासस्य इति पदम् अनुवर्तनीयम्। अनेन किं विधीयते? अनेन सूत्रेण दीर्घादेशो विधीयते। अतः दीर्घः इति पदम् अनुवर्तनीयम्। दीर्घः इणः किति इति सूत्रं वर्तते, तस्मात् दीर्घः इति पदम् अनुवर्त्यते। किंच लिटि लकारे भवति अभ्यासस्य दीर्घः, यद्यपि वृत्तौ लिटि इति नोक्तं तथापि व्यथो लिटि इति सूत्रात् लिटि इति पदम् अनुवर्तयितुं शक्यते। तेन लिटि अभ्यासस्य दीर्घो भविष्यति। अभ्यासे यः आदिः अकारः तस्य अकारस्य दीर्घो भवति लिटि लकारे। सूत्रस्य अर्थः अवगतः? अभ्यासस्य यः आदिः अकारः तस्य अकारस्य स्थाने दीर्घादेशः आकारादेशो भवति। रूपं वर्तते अस अ। पूर्वं यः अकारः सः अभ्यासस्य अकारः, सः अभ्यासस्य आदिः अकारः, तस्य अकारस्य स्थाने अनेन सूत्रेण दीर्घादेशो भवति। दीर्घादेशे कृते रूपं जातम् आ अस अ। आकारस्य अकारस्य च उभयोः स्थाने सवर्ण दीर्घः एकादेशो भवति। सवर्ण दीर्घे कृते रूपं जातम् आस अ सम्मेलने आस।
एधाम इति शब्देन योगे सम्मेलने एधामास। एधामास इति रूपम सिद्धम। एवमेव अन्येष्वपि वचनेषु अन्येष्वपि पुरुषेषु रूपाणि साधयितुं शक्यन्ते। एधामास, एधामासतुः, एधामासुः, एधामासीथ। अत्र इडागमो भवति आर्धात्वकस्य बलादेः इति सूत्रेण। यद्यपि तत् सूत्रम् अग्रे वर्तते, अत्रैव दातव्यम्। इडागमः भवति, इडागमः केन सूत्रेण भवति इति अत्र बोधनीयम्। अग्रे आगमिष्यति आर्धातुकस्य बलादेः इति सूत्रम्, तस्य आवश्यकता अत्रैव आगता। अशधातुः तस्मात् परः यः बलादिः आर्धातुकः कः थ इति। थ प्रत्ययः बलादिः अपि अस्ति, आर्धातुक संज्ञकोऽपि अस्ति। तस्य इडागमो भवति। इडागमे कृते रूपं जायते एधामासिथ। द्विवचने एधामासथुः, बहुवचने एधामास। उत्तम पुरुषैक वचने अपि एधामास। एवं च एधामास इति त्रीणि रूपाणि भवन्ति। प्रथम पुरुषैक वचने, मध्यम पुरुष बहुवचने, उत्तम पुरुष एवं उत्तम पुरुषे द्विवचने बहुवचने वसः वादेशे मसः मादेशे तस्यापि बलाद्यार्धातुकत्वात् इडागमे एधामासिव एधामासिम इति रूपं जायते। एवं च तेषु अपि अनुप्रयोगेषु सर्वाण्यपि रूपाणि लिटि लकारे साधितानि।